कालभैरव अष्टोत्तरशतनामावली। ॐ भैरवाय नमः। ॐ भूतनाथाय नमः। ॐ भूतात्मने नमः। ॐ भूतभावनाय नमः। ॐ क्षेत्रदाय नमः। ॐ क्षेत्रपालकाय नमः। ॐ क्षेत्रज्ञाय नमः। ॐ क्षत्रियाय नमः। ॐ विराजे नमः। ॐ श्मशानवासिने नमः। ॐ मांसाशिने नमः। ॐ सर्पराजसे नमः। ॐ स्मरान्तकृते नमः। ॐ रक्तपाय नमः। ॐ पावनाय नमः। ॐ सिद्धाय नमः। ॐ सिद्धिदाय नमः। ॐ सिद्धसेविताय नमः। ॐ कङ्काळाय नमः। ॐ कालशमनाय नमः। ॐ कळाय नमः। ॐ कालशमनाय नमः। ॐ कळाय नमः। ॐ काष्ठाय नमः। ॐ तनवे नमः। ॐ कवये नमः। ॐ त्रिनेत्रे नमः। ॐ बहुनेत्रे नमः। ॐ पिङ्गळलोचनाय नमः। ॐ शूलपाणये नमः। ॐ खड्गपाणये नमः। ॐ कङ्कालिने नमः। ॐ धूम्रलोचनाय नमः। ॐ अभीरवे नमः। ॐ नाथाय नमः। ॐ भूतपाय नमः। ॐ योगिनीपतये नमः। ॐ धनदाय नमः। ॐ धनहारिणे नमः। ॐ धनवते नमः। ॐ प्रीतिभावनाय नमः। ॐ नागहाराय नमः। ॐ नागपाशाय नमः। ॐ व्योमकेशाय नमः। ॐ कपालभृते नमः। ॐ कपालाज्ञाय नमः। ॐ व्योमकेशाय नमः। ॐ कपालभृते नमः। ॐ कपालाय नमः। ॐ कमनीयाय नमः। ॐ कलानिधये नमः। ॐ त्रिलोचनाय नमः। ॐ ज्वालनेत्राय नमः। ॐ त्रिशिखिने नमः। ॐ त्रिलोचनाय नमः। ॐ डिम्भाय नमः। ॐ शान्ताय नमः। ॐ शान्तजनप्रियाय नमः। ॐ वटुकाय नमः। ॐ वटुवेशाय नमः। ॐ खट्वाङ्गवरधारकाय नमः। ॐ भूताध्यक्षाय नमः। ॐ पशुपतये नमः। ॐ भिक्षुदाय नमः। ॐ परिचारकाय नमः। ॐ धूर्ताय नमः। ॐ दिगम्बराय नमः। ॐ शूराय नमः। ॐ हरिणाय नमः। ॐ पाण्डुलोचनाय नमः। ॐ प्रशान्ताय नमः। ॐ शान्तिदाय नमः। ॐ सिद्धाय नमः। ॐ शङ्कराय नमः। ॐ प्रियबान्धवाय नमः। ॐ अष्टमूर्तये नमः। ॐ निधीशाय नमः। ॐ ज्ञानचक्षुषे नमः। ॐ तपोमयाय नमः। ॐ अष्टाधाराय नमः। ॐ षडाधाराय नमः। ॐ सत्ययुक्ताय नमः। ॐ शिखीसखाय नमः। ॐ भूतदाय नमः। ॐ भूधराधीशाय नमः। ॐ भूपतये नमः। ॐ भूतरात्मजाय नमः। ॐ कङ्काळधारिणे नमः। ॐ मुण्डिने नमः। ॐ नागयज्ञोपवीतवते नमः। ॐ जृम्भणो मोहनस्तन्धाय नमः। ॐ भीमरणक्षोभणाय नमः। ॐ शुद्धनीलाञ्जनप्रख्याय नमः। ॐ दैत्यघ्ने नमः। ॐ मुण्डभूषिताय नमः। ॐ बलिभुजे नमः। ॐ बलान्धिकाय नमः। ॐ बलाय नमः। ॐ अबालविक्रमाय नमः। ॐ सर्वापत्तारणाय नमः। ॐ दुर्गाय नमः। ॐ दुष्टभूतनिवेशिताय नमः। ॐ कामिने नमः। ॐ कलानिधये नमः। ॐ कान्ताय नमः। ॐ कामिनीवशकृते नमः। ॐ वशिने नमः। ॐ सर्वसिद्धिप्रदाय नमः। ॐ वैश्याय नमः। ॐ प्रभवे नमः। ॐ विष्णवे नमः।